ओम श्री साईराम। ओम नमो भगवते वासुदेवाय। ओम श्री कृष्ण परमात्मने नमः। अथ पंचदशोऽध्यायः पुरुषोत्तमयोगः। श्रीभगवानुवाच ऊर्ध्वमूलमधःशाखम् अश्वत्थं प्राहुरव्ययम् छन्दांसि यस्य पन्नानि यस्तं वेद स वेदविद। अधश्चोत्वं प्रसिदासस्य शाखाः गुणप्रवृत्त्वा विषयप्रवालाः। अधस्तमूलान्यनुसन्ततानि कर्मानुबन्धीनि वनुस्ते योगे। ननुबभस्ते हततोऽतयद्यते नान्दो न चातुर्नवसङ्गतिष्ट्वा। अश्वत्थमेनं श्रुतियूथमूढं शस्त्रेणरचित्वा ततः पदं तत्परिमार्जितव्यं यस्मिन् जडाया निवर्तन्ति भूयः। तमेव चात्यं पुरुषं बबद्धे यदा प्रवृत्ते प्रसदा पुराणि नम्मानमोहाजितसङ्गदोषाः अत्यामदित्या विनिवृत्तकामाः। द्वन्द्वैर्विमुक्त्वा सुधयुक्तसञ्जैः यच्छन्ते मूढा पदमव्ययं तदा। अधःपातयति सूर्यो नदशाङ्गो न पावकः। यत्त्वन्मानविवर्तन्ते दत्त्वा बतरमम्मम। ममैवांशो जीवलोके जीवभूतस्तमावनः। मनःषष्ठानीन्द्रियाणि प्रकृतिस्थानि कस्यति हर्य।